प्रियमित्राणि नमस्कारः। दशमकक्ष्यायाः शेमुषी इति संस्कृतपाठ्यपुस्तकस्य अनुशिक्षणे भवतां स्वागतम्। अद्य वयं प्रथमं पाठं पठामः। पाठस्य नाम अस्ति शुचिपर्यावरणम् इति। अस्मिन् पाठे भागत्रयम् अस्ति। अद्य वयं द्वितीयं भागं पठामः। द्वितीयं श्लोकं पश्यामः। अधुना पदच्छेदं पश्यामः। कज्जलमलिनं धूमं मुञ्चति शतशकटीयानम्। वाष्पयानमाला सन्धावति वितरन्ति ध्वानम्। यानानां पङ्क्तयः हि अनन्ताः कठिनं संसरणम्। अधुना पदपरिचयं भावार्थं च पश्यामः। कज्जलमलिनम् इत्यत्र कज्जलमलिन इति अकारान्तपुल्लिङ्गशब्दः द्वितीया विभक्तिः एकवचनम्। एतत् पदं विशेषणम् अस्ति। कज्जलम् इव मलिनम् इत्यर्थः। कज्जलम् इव मलिनं कज्जलमलिनम्। कर्मधारयः समासः। धूमम् इत्यत्र धूम इति अकारान्तपुल्लिङ्गशब्दः द्वितीया विभक्तिः एकवचनम् अस्ति। एतत् पदं विशेष्यम् अस्ति। मुञ्चति इत्यत्र मुच् इति परस्मैपदी धातुः कर्तरि लट् लकारः प्रथमपुरुषः एकवचनम् अस्ति। त्यजति इत्यर्थः। शतशकटीयानम् इत्यत्र शतशकटीयान इति अकारान्तनपुंसकलिङ्गशब्दः प्रथमा विभक्तिः एकवचनम् अस्ति। अर्थात् शतशः यानानि इत्यर्थः। शतस्य शकटीयानानां समाहारः इति शतशकटीयानम्। द्विगुसमासः। वाष्पयानमाला इत्यत्र वाष्पयानमाला इति आकारान्तस्त्रीलिङ्गशब्दः प्रथमा विभक्तिः एकवचनम् अस्ति। रेलयानानां पङ्क्तिः इत्यर्थः। अत्र वाष्पयानानां माला वाष्पयानमाला षष्ठी तत्पुरुषः समासः अस्ति। सन्धावति इत्यत्र सम् इति उपसर्गः धाव इति धातुः परस्मैपदम्। कर्तरि लट् लकारः प्रथमपुरुषः एकवचनम् अस्ति। धावन्ति अस्ति इत्यर्थः। वितरन्ति इत्यत्र वितरन्ति इति ईकारान्तस्त्रीलिङ्गशब्दः प्रथमा विभक्तिः एकवचनम् अस्ति। वितरणं कुर्वति इत्यर्थः। अत्र वि इति उपसर्गः त्रि इति धातुः शत्रुप्रत्ययः अस्ति। स्त्रीत्वे ङीप्रत्ययः च अस्ति। ध्वानम् इत्यत्र ध्वान इति अकारान्त पुल्लिंग शब्दः
द्वितीया विभक्तिः एकवचनम् अस्ति। कोलाहलं शब्दम् इत्यर्थः। यानानाम् इत्यत्र यान इति अकारान्तनपुंसकलिङ्गशब्दः षष्ठी विभक्तिः बहुवचनम् अस्ति। वाहनानाम् इत्यर्थः। पङ्क्तयः इत्यत्र पङ्क्ति इति इकारान्तस्त्रीलिङ्गशब्दः प्रथमा विभक्तिः बहुवचनम् अस्ति। आवलयः इत्यर्थः। हि इति निश्चयार्थकम् अव्ययम् अस्ति। अनन्ताः इत्यत्र अनन्ता इति आकारान्तस्त्रीलिङ्गशब्दः प्रथमा विभक्तिः बहुवचनम् अस्ति। बहवः इत्यर्थः। कठिनम् इत्यत्र कठिन इति अकारान्तनपुंसकलिङ्गशब्दः प्रथमा विभक्तिः एकवचनम् अस्ति। दुस्तरम् इत्यर्थः। संसरणम् इत्यत्र संसरण इति अकारान्तनपुंसकलिङ्गशब्दः प्रथमा विभक्तिः एकवचनम् अस्ति। विचरणम् इत्यर्थः। अत्र सम् इति उपसर्गः श्री इति धातुः ल्युट् प्रत्ययः अस्ति। अधुना अन्वयं पश्यामः। शतशकटीयानं कज्जलमलिनं धूमं मुञ्चति। वाष्पयानमाला ध्वानं वितरन्ती सन्धावति। यानानां हि अनन्ताः पङ्क्तयः सन्ति। संसरणं कठिनम् अस्ति। अधुना भावं पश्यामः। शताधिकानि यानानि कज्जलम् इव मलिनं धूमं त्यजन्ति। रेलयानानि सम्यक् कोलाहलं कुर्वन्ति धावन्ति सन्ति। यानानाम् अनन्ताः पङ्क्तयः दृश्यमानाः सन्ति। मनुष्याणां मार्गे विचरणं गमनं च क्लेशकरम् अस्ति। अतः स्वच्छं पर्यावरणं प्रति गच्छामः। अधुना भावावबोधनं पश्यामः। कज्जलमलिनं धूमं मुञ्चति इत्यस्मिन् वाक्ये क्रियापदं किम् अस्ति? कज्जलमलिनं धूमं मुञ्चति इत्यस्मिन् वाक्ये मुञ्चति इति क्रियापदम् अस्ति। मुञ्चति इति पदस्य कः अर्थः? मुञ्चति इति पदस्य त्यजति इति अर्थः। शतशकटीयानम् इति पदस्य कः अर्थः? शतशकटीयानम् इति पदस्य शताधिकानि यानानि इति अर्थः। शताधिकानि यानानि कं त्यजन्ति? शताधिकानि यानानि धूमं त्यजन्ति। शताधिकानि यानानि कीदृशं धूमं त्यजन्ति? शताधिकानि यानानि कज्जलम् इव मलिनं धूमं त्यजन्ति। कानि कज्जलम् इव मलिनं धूमं त्यजन्ति? यानानि कज्जलम् इव मलिनं धूमं त्यजन्ति। कति यानानि कज्जलम् इव मलिनं धूमं त्यजन्ति? शताधिकानि यानानि कज्जलम् इव मलिनं धूमं त्यजन्ति। वाष्पयानमाला अर्थात् रेलयानम्। वितरन्ति इति पदस्य कः अर्थः अस्ति? वितरन्ति इति पदस्य वितरणं कुर्वति इति अर्थः अस्ति। रेलयानानि किं कुर्वन्ति? रेलयानानि
कोलाहलं कुर्वन्ति। कोलाहलं कुर्वन्ति रेलयानानि कुत्र गच्छन्ति? कोलाहलं कुर्वन्ति रेलयानानि गन्तव्यस्थानं गच्छन्ति। कोलाहलं कृत्वा रेलयानानि किं कुर्वन्ति? कोलाहलं कृत्वा रेलयानानि धावन्ति। कस्य प्रसारणं कृत्वा रेलयानानि धावन्ति? ध्वनेः प्रसारणं कृत्वा रेलयानानि धावन्ति। केषां पङ्क्तयः सन्ति? यानानां पङ्क्तयः सन्ति। यानानां कति पङ्क्तयः सन्ति? यानानाम् अनन्ताः पङ्क्तयः सन्ति। किं मनुष्याणां गमनं सुखकरम् अस्ति? न, मनुष्याणां गमनं क्लेशकरम् अस्ति। मनुष्याणां कुत्र गमनं क्लेशकरम् अस्ति? मनुष्याणां मार्गे गमनं क्लेशकरम् अस्ति। अधुना तृतीयं श्लोकं पश्यामः। अधुना पदच्छेदं पश्यामः। वायुमण्डलं भृशं दूषितं न हि निर्मलं जलं कुत्सितवस्तुमिश्रितं भक्ष्यं समलं धरातलं करणीयं बहिः अन्तर्जगति तु बहु शुद्धीकरणं शुचिपर्यावरणम्। अधुना पदपरिचयं भावार्थं च पश्यामः। वायुमण्डलम् इत्यत्र वायुमण्डल इति अकारान्तनपुंसकलिङ्गशब्दः प्रथमा विभक्तिः एकवचनम् अस्ति। एतत् पदं विशेष्यम् अस्ति। वातावरणम् इत्यर्थः। अत्र वायोः मण्डलं वायुमण्डलम् इति षष्ठीतत्पुरुषः समासः अस्ति। भृशम् इत्यत्र भृश इति अकारान्तनपुंसकलिङ्गशब्दः द्वितीया विभक्तिः एकवचनम् अस्ति। एतत् क्रियाविशेषणम् अस्ति। अतिशयः इत्यर्थः। दूषितम् इत्यत्र अकारान्तनपुंसकलिङ्गशब्दस्य प्रथमा विभक्तेः एकवचनान्तं रूपम् अस्ति। एतत् पदं विशेषणम् अस्ति। प्रदूषितम् इत्यर्थः। अत्र दूषि इति निजन्तधातुः क्तप्रत्ययः अस्ति। न इति निषेधार्थकम् अव्ययम् अस्ति। नास्ति इत्यर्थः। हि इति निश्चयार्थकम् अव्ययम् अस्ति। निर्मलम् इत्यत्र निर्मल इति अकारान्तनपुंसकलिङ्गशब्दः प्रथमा विभक्तिः एकवचनम् अस्ति। एतत् पदं विशेषणम् अस्ति। स्वच्छम् इत्यर्थः। अत्र निर्गतः मलः यस्मात् तत् निर्मलम् प्रादिबहुव्रीहि समासः अस्ति। जलम् इत्यत्र जल इति अकारान्तनपुंसकलिङ्गशब्दः प्रथमा विभक्तिः एकवचनम् अस्ति। एतत् पदं विशेष्यम् अस्ति। नीरम् इत्यर्थः। कुत्सितवस्तुमिश्रितम् इत्यत्र कुत्सितवस्तुमिश्रित इति
अकारान्त नपुंसकलिंग शब्दः प्रथमा विभक्ति एकवचनम् अस्ति। अभोज्य वस्तुभिः सम्मिश्रितम् इत्यर्थः। अत्र कुत्सितं वस्तु कुत्सितवस्तु इति कर्मधारयः समासः। कुत्सितवस्तुभिः मिश्रितं कुत्सितवस्तु मिश्रितम् इति तृतीया तत्पुरुषसमासः च अस्ति। भक्ष्यम् इत्यत्र भक्ष्य इति अकारान्त नपुंसकलिंग शब्दः प्रथमा विभक्तिः एकवचनम् अस्ति। भोक्तुं योग्यम् इत्यर्थः। समलम् इत्यत्र समल इति अकारान्त नपुंसकलिंग शब्दः प्रथमा विभक्तिः एकवचनम् अस्ति। मलयुक्तम् इत्यर्थः। अत्र मलेन सह विद्यते इति समलम्। सः पूर्वपद बहुव्रीहिः समासः। धरातलम् इत्यत्र धरातल इति अकारान्त नपुंसकलिंग शब्दः प्रथमा विभक्तिः एकवचनम् अस्ति। पृथिवी इत्यर्थः। अत्र धरायाः तलं धरातलम् इति षष्ठी तत्पुरुषः समासः अस्ति। करणीयम् इत्यत्र करणीय इति अकारान्त नपुंसकलिंग शब्दः प्रथमा विभक्तिः एकवचनम् अस्ति। कर्तव्यम् इत्यर्थः। अत्र क्री इति धातुः कर्मणि अनीयर् प्रत्ययः अस्ति। बहिरन्तर्जगति बहिः अन्तः जगति इति विच्छेदः। अत्र विसर्गसन्धिः अस्ति। बहिः इति अव्ययम् अस्ति। बहिर्भागः इत्यर्थः। अन्तः इति अव्ययम् अस्ति। जगति इत्यत्र जगत् इति तकारान्त नपुंसकलिंग शब्दः सप्तमी विभक्तिः एकवचनम् अस्ति। संसारे इत्यर्थः। तु इति अव्ययम् अस्ति। बहु इति अव्ययम् अस्ति। अधिकम् इत्यर्थः। शुद्धीकरणम् इत्यत्र शुद्धीकरण इति अकारान्त नपुंसकलिंग शब्दः प्रथमा विभक्तिः एकवचनम् अस्ति। स्वच्छीकरणम् इत्यर्थः। अधुना अन्वयं पश्यामः। वायुमण्डलं हि भृशं दूषितम् अस्ति। निर्मलं जलं न अस्ति। कुत्सितवस्तुमिश्रितं भक्ष्यम् अस्ति। समलं धरातलम् अस्ति। बहिः अन्तः जगति तु बहुशुद्धीकरणं करणीयम् अस्ति। अधुना भावं पश्यामः। एतत् वायुमण्डलम् अत्यन्तं दूषितं जातम् अस्ति। अधुना महानगरेषु स्वच्छं निर्मलं जलं तु न दृश्यते एव। रसायनादीनां मिश्रणेन भोज्यपदार्थाः अपि नष्टाः जाताः सन्ति। पुनश्च धरातले सर्वत्र मलिनता दृश्यते। अधुना अन्तःकरणस्य बहिर्जगतः च शुद्धीकरणस्य अत्यन्तम् आवश्यकता अस्ति। अधुना भावावबोधनं पश्यामः। वायुमण्डलं कीदृशम् अभवत्? वायुमण्डलं दूषितम् अभवत्। वायुमण्डलं कियद्दूषितम् अभवत्? वायुमण्डलम् अत्यन्तं दूषितम् अभवत्। जलं कीदृशम् अस्ति? जलं मलिनम् अस्ति। भोजनं कीदृशम् अस्ति? भोजनम् अभोज्यपदार्थैः मिश्रितम् अस्ति। धरातलं कीदृशम् अस्ति? धरातलं मलिनम् अस्ति। शुद्धीकरणं कुत्र करणीयम्? शुद्धीकरणं बहिः जगति करणीयम्।
किं बहिः जगति एव शुद्धीकरणं करणीयं न, अन्तर्जगति अपि शुद्धीकरणं करणीयम्। अधुना चतुर्थं श्लोकं पश्यामः। अधुना पदच्छेदं पश्यामः। कञ्चित् कालं नय माम् अस्मात् नगरात् बहु दूरं प्रपश्यामि ग्रामान्ते निर्झरनदीपयः पूरम् एकान्ते कान्तारे क्षणम् अपि मे स्यात् सञ्चरणम्। अधुना पदपरिचयं भावार्थं च पश्यामः। कञ्चित् इति अव्ययपदम् अस्ति, स्वल्पम् इत्यर्थः। कालम् इत्यत्र काल इति अकारान्तपुल्लिङ्गशब्दः द्वितीया विभक्तिः एकवचनम् अस्ति। समयं यावत् इत्यर्थः। नय इत्यत्र नि इति धातुः उभयपदी कर्तरी लोट्लकारः मध्यमपुरुषः एकवचनम् अस्ति। प्रापय इत्यर्थः। माम् इत्यत्र अस्मद् इति दकारान्तसर्वनाम पुल्लिङ्गशब्दः द्वितीया विभक्तिः एकवचनम् अस्ति। माम् अर्थात् कविम् इत्यर्थः। अस्मान् नगरात् अत्र अस्मात् नगरात् इति विच्छेदः अस्ति। अत्र अनुनासिकसन्धिः अस्ति। अस्मात् इत्यत्र अस्मद् इति दकारान्तसर्वनाम नपुंसकलिङ्गशब्दः पञ्चमी विभक्तिः एकवचनम् अस्ति। एतस्मात् इत्यर्थः। नगरात् बहु अत्र नगरात् बहु इति विच्छेदः। अत्र जष्ट्वसन्धिः अस्ति। नगरात् इत्यत्र नगर इति अकारान्तनपुंसकलिङ्गशब्दः पञ्चमी विभक्तिः एकवचनम् अस्ति। महानगरात् इत्यर्थः। बहु इति अव्ययपदम् अस्ति। अधिकम् इत्यर्थः। दूरम् इत्यत्र दूर इति अकारान्तनपुंसकलिङ्गशब्दः द्वितीया विभक्तिः एकवचनम् अस्ति। सुदूरम् इत्यर्थः। प्रपश्यामि इत्यत्र दृश् इति परस्मैपदी धातुः कर्तरी लट्लकारः उत्तमपुरुषः एकवचनम् अस्ति। अवलोकयामि इत्यर्थः। ग्रामान्ते इत्यत्र ग्रामान्त इति अकारान्तपुल्लिङ्गशब्दः सप्तमी विभक्तिः एकवचनम् अस्ति। ग्रामाद् बहिः इत्यर्थः। अत्र
ग्रामस्य अन्तः ग्रामान्तः षष्ठी तत्पुरुषः समासः अस्ति। तस्मिन् ग्रामान्ते निर्झरनदीपयः पूरम् इत्यत्र निर्झरनदीपयः पूर इति अकारान्तनपुंसकलिङ्गशब्दः द्वितीया विभक्तिः एकवचनम् अस्ति। निर्झरः नदी जलेन पूर्णं सरः इत्यर्थः। निर्झराः च नद्यः च पयः पूरं च इति एतेषां समाहारः निर्झरनदीपयः पूरम् इति द्वन्द्वसमासः। एकान्ते इत्यत्र एकान्त इति अकारान्तनपुंसकलिङ्गशब्दः सप्तमी विभक्तिः एकवचनम् अस्ति। जनरहिते इत्यर्थः। कान्तारे इत्यत्र कान्तार इति अकारान्तनपुंसकलिङ्गशब्दः सप्तमी विभक्तिः एकवचनम् अस्ति। वने इत्यर्थः। क्षणम् इत्यत्र क्षण इति अकारान्तपुल्लिङ्गशब्दः द्वितीया विभक्तिः एकवचनम् अस्ति। एकक्षणं यावत् इत्यर्थः। अपि इति अव्ययपदम् अस्ति। मे इत्यत्र अस्मद् इति दकारान्तसर्वनामपुल्लिङ्गशब्दः षष्ठी विभक्तिः एकवचनम् अस्ति। मम इत्यर्थः। स्यात् इत्यत्र अस् इति परस्मैपदी धातुः कर्तरि विधिलिङ्लकारः प्रथमपुरुषः एकवचनम् अस्ति। भवेत् इत्यर्थः। सञ्चरणम् इत्यत्र सञ्चरण इति अकारान्तनपुंसकलिङ्गशब्दः प्रथमा विभक्तिः एकवचनम् अस्ति। भ्रमणम् इत्यर्थः। अधुना अन्वयं पश्यामः। कञ्चित् कालं माम् अस्मान् नगरात् बहुदूरं नय। ग्रामान्ते निर्झरनदीपयः पूरं प्रपश्यामि। एकान्ते कान्तारे क्षणमपि मे सञ्चरणं स्यात्। अधुना भावं पश्यामः। कविः वदति यत् माम् अस्मात् नगरात् स्वल्पाय कालाय बहुदूरं नयतु। तत्र अहं झरान् नदीः पुष्करिणीः च पश्यामि। यदि अस्माकम् एकान्ते वनप्रदेशे क्षणकालं यावत् अपि विचरणं भवति तर्हि मम महान् आनन्दः भवेत्। अतः शुचिपर्यावरणं प्रति गन्तुं प्रयत्नं कुर्मः। अर्थात् सर्वत्र स्वच्छं वातावरणं निर्मामः। अधुना भावावबोधनं पश्यामः। वयं कस्मात् दूरं गच्छामः? वयम् अस्मात् नगरात् दूरं गच्छामः। कियतः कालस्य कृते अस्मान् इतः नयतु? कस्यचित् कालस्य कृते अस्मान् इतः नयतु। ग्रामात् बहिः गत्वा वयं किं करिष्यामः? ग्रामात् बहिः गत्वा वयं नदीः निर्झरान् पुष्करिणीः च द्रक्ष्यामः। अस्माकं सञ्चरणं कुत्र स्यात्? अस्माकं सञ्चरणं वने स्यात्। कीदृशे वने अस्माकं सञ्चरणं स्यात्? एकान्ते वने अस्माकं सञ्चरणं स्यात्। केषां सञ्चरणम् एकान्ते वने स्यात्? अस्माकं सञ्चरणम् एकान्ते वने स्यात्।
किं वने स्वच्छं वातावरणम् अस्ति? आम्, वने स्वच्छं वातावरणम् अस्ति। किं भवन्तः अपि स्वच्छं वातावरणम् इच्छन्ति? आम्, वयम् अपि स्वच्छं वातावरणम् इच्छामः। वातावरणं स्वच्छं कर्तुं किं करणीयम्? वातावरणं स्वच्छं कर्तुं वृक्षारोपणं करणीयम्। मित्राणि, एषः द्वितीयः भागः अत्रैव समाप्तः। अग्रिमे तृतीये भागे वयं पुनः मेलिष्यामः। धन्यवादः।